प्रारम्भं करोतु महोदय, गणेशमहोदय। ओम श्री गुरुभ्यो नमः। वक्रतुण्डमहाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवति मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। येनाक्षरसमाम्नायम् आदिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिसूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वागर्थाविव सम्पृक्तो प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरा। ॐ सहना भवतु ॐ सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। धन्यवादः महोदय। तत्र केचन दोषाः सन्ति, तत् समीकर्तव्यम्। Sure, sure. Thank you. अस्तु, इदानीं महोदय, आं महोदय, अहं प्रश्नत्रयं पृच्छामि। अन्तिम कक्षायाः अन्तिमे पृच्छतु महोदय। इदानीं किञ्चित् अग्रे गच्छामः। आम्। दृश्यते वा? अग्रिमं सुभाषितं कः पठितुमिच्छति? हर्ष महोदय। प्रदोषे दीपकरश्चन्द्रः प्रभाते दीपको रविः त्रैलोक्ये दीपको धर्मः सुपुत्रः कुलदीपकः। अर्थं वक्तुं प्रयत्नं करोति वा? प्रदोष काल दीपकरश्चन्द्र do the deep. अन्यः कोऽपि प्रयत्नं करोति वा? Shall I try? In the when there is a pradosh, that time moonlight will be the also get highlighted instead of sun. Is it right? First sentence. What is, first of all you should say what is pradosha kala. Pradosha kala means where the sun is hidden. That time moon light is also gives light to the prakriti. Can you say it is evening time? Yeah. Pradoshe. Pradoshe deepakarah. He chandraha deepakarah bhavati.
प्रदोषकाले चन्द्रः दीपकरः भवति। प्रभाते दीपकः रविः। प्रभाते इत्युक्ते किं? Morning. सुप्रभातं विषयः। Yes. प्रभाते। तदनन्तरं त्रैलोक्ये दीपको धर्मः। Doing right thing is the light. When? And Where? in all the three words, so Swarga, Prithvi and Narak, all three, is it Trailokya? नरकः नास्ति, बहु शब्दः आगच्छति। धरती आकाश पाताल। सर्वे म्यूट् कुर्वन्तु, बहु कोलाहलः भवति। त्रैलोक्यः इत्युक्ते स्वर्गः, भूमिः, पातालः। नरके अस्माकं किञ्चिदपि नास्ति, तत्र चाय्स् न भवति किल। त्रैलोक्ये दीपकः धर्मः। किञ्चिदपि धर्ममार्गे गन्तव्यं, किञ्चिदपि धर्मकार्यं करणीयं, तत्सर्वं त्रैलोक्ये एव भवति इति अर्थः। तदनन्तरं सुपुत्रः कुलदीपकः। सुपुत्रः कः? A good son. Good children. Good son in what sense? Moral values. Sorry, go ahead. Who do his dharma right? Son. Satputra. सत्पुत्रः। आम्, यः पुत्रः सन्मार्गे गच्छति and he also is the leads the way for all the family members. Samyak tanoti iti sansare. सम्यक् सम्यक्, बहु जानाति भवति। सम्यक्। अस्तु। Now, what is pradosha? Can you give me the pada vibhaga? प्रदोषः, प्रदोषकाल इत्युक्ते सन्ध्यासमयः, तदा सूर्यास्तमानं भवति किल, तत् समये तत्र किञ्चित् दोषः इति उच्यन्ते। तत् समये दीपकरः चन्द्रः भवति। But why is it a dosha? That I don't know. Maybe because sun sets, we all need sun's light and rays. So that's why they consider this setting of sun as pradosha kala. Okay. Dhanyawada. अवगतं वा? आम्। अग्रिम सुभाषितं पश्यामः वा? महोदय एक विचारं वदतु महोदय। संध्या समये whether it's dawn or dusk, both are संध्या, प्रदोष समये किं भविष्यति चेत् तत्समये मम दृष्टिः we can't see very clearly. In the night, with light also we can see, we can switch on the light and see, whereas in the morning there is always the sun. At this time, whether you switch on the light or you don't switch on the light, it doesn't matter. It's very difficult to see. So that is this one for dosha. So it is Asmakam madhya dosham asti. It is the twilight state. Your mind will be in the twilight state. Twilight state. So you have to finish off doing the bhojanam and the sandhya kalam, everything before that pradosha kale. After that it becomes dosha kale and digestion will not happen. This is the thought of Thursdays. सम्यक् सम्यक्, बहु सम्यक्। अग्रिमं सुभाषितं पश्यामः वा? कः पठितुम् इच्छति? I can. Shaneri? Mattam pramattamun pramattum muntam.
प्रमत्तम् उन्मत्तम् उन्मत्तम् प्रमत्तम् उन्मत्तम् प्रमत्तम् उन्मत्तम् सुप्तं बालं चित्रयं स्त्रियं स्त्रियं जडं प्रपन्नं विरतं भीतं न रिपुं हन्ति धर्मवित् अत्र अर्थं कः वक्तुम् इच्छति? कार्तिक महोदय प्रयत्नं करोति वा? आं महोदय। मत्तं प्रमत्तं उन्मत्तं सुप्तं बालं स्त्रियं जडं, इदं सर्वे विशेषणः। हन्ति अत्र क्रियापदः भविष्यति। इदं कोऽपि यदि कोऽपि धर्मविद् भविष्यति, इदं विशेषणम्, इदं सर्वे विशेषणं मत्तं, यदि कोऽपि मत्तं भविष्यति अथवा प्रमत्तं भविष्यति अथवा उन्मत्तं भविष्यति अथवा सुप्तम् अथवा बाल स्त्रिय कोऽपि न हन्ति। रिपुं भीतं प्रपन्नं कोऽपि न हन्ति, तस्य अर्थं। So if I were to explain in English, these are all negative qualities or the positive qualities of the wrong things happening. If somebody is following dharma, that person can never be destroyed by any of these. एवं न महोदय, अहं एतत् धर्मवित् यः अस्ति, the one who is righteous, सः रिपुं न हन्ति। कीदृशं रिपुं न हन्ति? मत्तं रिपुं न हन्ति। पुनः प्रमत्तं रिपुं न हन्ति, उन्मत्तं रिपुं न हन्ति। He will not kill these people. मत्तः इत्युक्ते कः? One who is drunk. न, मत्तः इत्युक्ते सः बुद्धि, सः he is not alert, not in his control. That person who is not attentive, सः मत्तः. Okay. सः सावधानेन न भविष्यति, सः मत्तः। तादृशं रिपुं शत्रुं धर्मवित् न हन्ति। अवगतं? तदनन्तरं प्रमत्तम् इत्युक्ते यः मदिरा पीत्वा he doesn't have control on his thinking capabilities, सः प्रमत्तः। उन्मत्तः इत्युक्ते the person who has no balance, mental balance, सः उन्मत्तः। तदनन्तरं सुप्तं, the person who is sleeping. Then balam, boy. Even if he is an enemy, you cannot kill a boy. Then striyam, not a woman. Even if she is an enemy, you cannot kill. Then jadam. Jadam is alasaha. You can also say viveka jnana shunyah iti api vaktum shakyate. Tadanantaram prapannam.
प्रपन्नः यः अस्माकं शरणम् आगतः सः प्रपन्नः तम् अपि रिपुं न हन्ति धर्मवित् तदनन्तरं विरथं यस्य समीपे रथः नास्ति What does it mean? What is the meaning of Viratham? Ratha, the one who doesn't have a chariot, who is so he also cannot be killed. Tadanantaram bhitam, the one who is afraid. Right. So Prapanna. these What is prapanna? Prapanna is Sharanagataha, Yeah. the one who has surrendered. So a dharmavit, this is applicable to kings in general, but some of them we also come across in our daily lives, isn't it? We will be angry with somebody, they'll be doing harming our lives. We get krodhaha bhavati kila. So, avagatam? So should not kill this kind of people, right? That's the dharma. Hanti iti kriyapadam. Ripum na hanti. Kaha ripum na hanti? Dharmavit. Yaha dharmavit asti. Saha ripum na hanti. Ripum कीदृशं रिपुं न हन्ति मत्तं रिपुं न हन्ति प्रमत्तं रिपुं न हन्ति उन्मत्तं रिपुं न हन्ति सुप्तं रिपुं न हन्ति बालं रिपुं न हन्ति एवं Mahodaya, actually I didn't get the second line connect with the first line. The second line is clear that those who Sharanagata, whom the Dharmavat people will not kill. But how it is linked to first line? Same. The one Kriya Padam is there for entire Subhashitam. Hanti is the Kriya Padam. That applies to all. Okay. So, mattah, as you said, mattah ripum na hanti dharmavit, right? Dharmavit, dharmavit yaha asti, the righteous person, he will not kill a matta, that fellow who is not attentive, who's lost his thoughts, whose mind is elsewhere. Okay. And balam striyam, what is here? Striyam means Stri, Women. woman. And jadam? Jadam ityukte saha actually jadam is they say lazy, but here it is not only lazy, he is viveka jnana shunyah. Okay, sure. Thank you. Mahodaya, can we say like this? Dharmavit, mattam, pramattam, unmattam, sutam, balam, striyam, stiram, striyam, jadam, prabannam, viratam, bhitam, cha, nas ripum hanti. Bhitam cha ripum nahanti. Tatra suptam id Suptam. It is not sutam, suptam. Pa and ta. Suptam. So what is the meaning of pramattam? Pramattaha is intoxicated. Intoxicated means one who is drunk. Okay. And what is unmattam? Unmattaha is one who is not having this. Mental balance. Mental balance, yes. No, who is quite aggressive without considering human values, he is just behaving abnormal.
No. With Unmattudu. In total, it can be without mental balance. Imbalance. Mental balance. Mental imbalance. Buddhi bhrashtah. Okay, buddhi prashta. Avagatam va? Hanti means killer. Hanti, kills. Kills. Ripum is enemy. Ripuhu is shatru. Okay. What do you mean by Viratham? Viratham means a chariot. Ratham. Viratham. Rathaha is chariot. Virathaha, the one who doesn't have a chariot. Viratham ripum. Okay. Na hanti dharmavit. Agre gachamah va? Mahoday, previous one, please explain one more time. Previous one. Yes. Pradoshe Deepakaraha Chandraha. Prabhate Deepakaha Ravihi. Trailokye Deepako Dharmaha. Suputraha Kuladipakaha. Pradosha Kale, nowadays we have electricity. Those days they didn't have electricity, no? So, if sun sets, then they had to use these oil lamps or whatever. So that time, Chandra, the light of Chandra would help them a lot. So, Pradoshe Deepakaraha Chandraha. Tat samaye, Pradosha samaye. Atra Pradoshe Prabhate Trailokye iti. तत्सर्वम् इदानीं भवन्तः पठितवन्तः गतकक्ष्यायां. सप्तमी विभक्ति. Yes. महोदय सम्यक् जानाति. Second case, no? अतः प्रदोषे दीपकरः चन्द्रः. चन्द्रः दीपकरः भवति. The one who gives light. प्रभाते दीपको रविः. Morning sun gives light. Trailokye Deepakaha Dharmaha. In all the three worlds, dharma, our righteous conduct, that helps us. Actually, when we say when we are troubled, we usually blame somebody, no? So that once I was hearing this Shankaracharya, Sringeri, his speech, I was saying, he was so beautiful. He has very beautifully said, we keep on blaming others and we keep on saying he is a good person, he is a bad person. Nothing like that. Everything is from us only. Whatever deeds we do, we get accordingly, we get all these relationships, these friendships, whatever. So we our own selves are responsible. So Trailokye Deepako Dharmaha. So whatever way we conduct ourselves, that will be helping us, lighting our path, that we can say. Suputraha Kuladipakaha. The righteous son will be the torch bearer, we can say. He will help the next generations also and previous generations also. Yes. Mahoday. एक प्रश्नः अस्ति महोदय. हन्ति बहुवचनं पदस्य बहुवचनं किं भविष्यति इति. हन्ति हतः. धन्यवादः. इदानीं अत्र क्रमेण गच्छामः. प्रथमम् अळगप्पन् महोदय वदति. बालकः किं पठति?
बालकः ग्रन्थायां पठति ग्रन्थं पठति बालकः ग्रन्थं पठति बालकः ग्रन्थाः पठति बालकः ग्रन्थायां पठति ग्रन्थान् ग्रन्थं ग्रन्थान् ग्रन्थान् बालकः ग्रन्थान् पठति अग्रिमः कः दिव्या अस्ति वा धन्यवादः बालकः ग्रन्थां पठन्ति बालकाः अत्र पश्यतु बालकः एकवचनं ग्रन्थः एकवचनम् अतः ग्रन्थं बालकः ग्रन्थाः बालकः एकवचनं ग्रन्थाः इति बहुवचनम् अतः बालकः ग्रन्थान् पठति तदनन्तरं बालकाः ग्रन्थः पठति बहवः बालकाः एकमेव ग्रन्थं पठन्ति तदा वदतु बालकाः ग्रन्थं पठन्ति बालकाः ग्रन्थं पठन्ति एकमेव ग्रन्थं बालकाः पठन्ति द्वितीय वाक्ये अत्र बालकः ग्रन्थान् पठति one boy reads many ग्रन्थास् अवगतम् अग्रिमः कः मैम आरती बालकाः ग्रन्थान् पठन्ति बालकाः ग्रन्थान् पठन्ति अग्रिमः अग्रिमः कः आर्याशा yes that's Ami sorry Ami महोदय वदतु महिला पर्वतम् आरोहति महिला पर्वतम् आरोहति किमर्थम् इत्युक्ते एकमेव पर्वतम् अस्ति तत्र पर्वतः अस्ति अतः पर्वतम् आरोहति अग्रिमः कः गणेश गणेश महोदय वदतु महिला पर्वतान् आरोहति सम्यक् महिला पर्वतान् आरोहति किमर्थं बहवः पर्वताः सन्ति अग्रिमः कः गायत्री महोदय वदतु महिलाः पर्वतम् आरोहति अत्र टङ्कणदोषः अस्ति महिलाः आरोहन्ति महिलाः बहुवचनं आरोहन्ति अत्र महिलाः पर्वतम् आरोहन्ति बहवः महिलाः एकमेव पर्वतम् आरोहन्ति many women climb one mountain अत्र महिलाः पर्वताः आरोहति महिलाः पर्वताः आरोहन्ति अत्रापि टङ्कणदोषः अस्ति महिलाः अस्ति अतः आरोहन्ति
महिलाः Parvataha. ah, It may be Parvataha, it may be also Mahilaha Parvatan Arohanti. Tadanantaram. If anybody did not understand these sentences, please. Gajaha. Gajaha Simha Pashyati. Gajaha Simham Pashyati. Gajaha Simham Pashyati. Pashyati. कार्तिक महोदय वा अग्रिमः? कल्पना महोदय अस्ति चेत् भविष्यति। अस्तु, गजाः सिंहान् पश्यन्ति। गजाः सिंहं पश्यन्ति। अत्रापि टङ्कणदोषः अस्ति। गजाः पश्यन्ति। What is Tankana dosha? Tankana, typing. Oh, typing. Tankana. Tankana. गजाः एकनिमिषं सर्वे म्यूट् कुर्वन्तु। गजाः सिंहं पश्यन्ति। गजाः सिंहान् पश्यन्ति। No. Simhaha. अत्र गजाः सिंहं एकनिमिषं पश्यन्ति। If one is there, one Sinha is there, then Gajaha Sinham Pashyanti. And if so many lions are there, then Gajaha Sinhan Pashyanti. Gajaha Simhan Pashyanti. Agrimah kah? Pashyanti. सर्वे म्यूट् कुर्वन्तु। एकनिमिषं सर्वेषां म्यूट् करणीयम्। आम्, इदानीं कः वदति? माधवी महोदय वा? गजः सिंहान् पश्यति। गजः सिंहान् पश्यति। बहवः सिंहाः सन्ति, एकः गजः अस्ति, अतः गजः सिंहान् पश्यति। अग्रिमः का? मीनाक्षी वा? भक्ता देवं नमति। भक्ताः देवान् नम्यन्। देवः इति एकवचनम् अस्ति किल? देवम्। ओके। भक्ताः देवं नमति। भक्तः देवां नमति। अत्र प्रथम वाक्ये भक्ताः इति बहुवचनम्, अतः भक्ताः नमन्ति। द्वितीयवाक्ये भक्तः एकवचनम्, अतः भक्तः देवान् नमति। देवान् नमति। तदनन्तरं मुरली महोदय। भक्ताः देवान् नमन्ति। भक्ताः देवान् नमन्ति। अग्रिमः कः? निर्मल महोदय वदतु। भक्तः देवं नमति। भक्तः देवं नमति। अग्रिमः?
निरञ्जन हाँ छात्राः अभ्यास लिखति हाँ छात्राः अभ्यासान् लिखन्ति छात्राः बहुवचनम् अभ्यासाः इत्यपि बहुवचनं लिखन्ति लिखन्ति छात्राः अभ्यासान् लिखन्ति अग्रिमः का अहं महोदय प्रीति प्रीति महोदय वदतु छात्राः अभ्यासः लिखति छात्राः अभ्यासं लिखन्ति छात्राः अभ्यासं लिखन्ति अग्रिमः कः प्रिया छात्राः अभ्यासं लिखन्ति छात्राः अभ्यासं अत्र छात्रा छात्रा इति स्त्रीलिङ्गमस्ति छात्रा बालिका छात्रा एकमेव छात्रा अस्ति छात्रा अभ्यासं लिखति रमेश महोदय छात्रा अभ्यासान् लिखन्ति छात्रा एकवचनं छात्रा अभ्यासान् लिखन्ति लिखति धन्यवादः रीटा महोदय I will do. Can I do? आं महोदय बालिका आहारः खादति बालिका आहारं खादति बालिका आहारं खादति बालिकाः आहारः खादति बालिकाः आहारान् खादन्ति अग्रिमः बालिकाः आहारः खादति बालिकाः आहारं खादन्ति अग्रिमः कः Should I do, ma'am? बालिकाः आहाराः खादति बालिकाः आहारान् खादन्ति बालिकाः आहारान् खादन्ति इदानीं अत्र अग्रिमः कः सुन्दरी महोदय वा सुन्दरी महोदय नास्ति वा सन्तोष महोदय अस्ति वा सन्तोष भवती करोतु तदनन्तरं सुन्दरी महोदय I can't see anything. There is nothing I can see. Teacher teaches a lesson. But टीचर इत्युक्ते किं संस्कृते? Okay. शिक्षिका. शिक्षकः. Lesson is what? Patham. शिक्षकः पाठं teaches पाठयति. Okay. गुरुः अत्र गुरुः इति अस्ति. गुरुः शिक्षकः अध्यापकः. सुन्दरी महोदय. अध्यापकाः पाठं पाठयन्ति. अध्यापकाः गुरुः गुरवः you can say. गुरवः पाठं पाठयन्ति. सुकन्या महोदय अस्ति वा? Teachers teach lessons. Guravah patham
पाठयन्ति पाठयन्ति गुरवः अत्र लेसन्स् इति बहुवचनमस्ति किल अतः पाठान् पाठयन्ति विन्ध्या नास्ति वा योगेश महोदय अस्ति वा सः अपि नास्ति अस्तु अळगप्पन् महोदय अमी महोदय Yes. Teacher, so Guruhu Pathan Pathayanti. Sorry, Pathayanti. Guruhu Pathan Guruhu Pathayati. Teacher teaches. Guruhu Pathayati. किं पाठयति पाठान् पाठयति आरती महोदय जननी जननी शिक्षुः जननी शिशुं लालयति जननी शिक्षुं लालयति दिव्या Yes, ma'am. जननी शिशुः बहवः शिशवः सन्ति तत्र बेबीस् शिशुवः शिशून् जननी शिशु लालयन्ति लालयति एकमेव माता जननी अस्ति लालयति जननी लालयति कान् लालयति शिशून् लालयति Many babies are there, only one Janani is there. Ganesh Mahoday. Ganesh Mahoday. Yeah, I'm trying. Janani. Many mothers. See, first what you have to do is, you take the Kriya Padam later. First you identify this Kartru Padam. That is, here it is mother or teacher in these sentences. So mother is singular. Mothers is Bahuvachanam. Mothers and only one baby in this sentence. Jananyah shishum lalayanti. Jananyah shishum lalayanti. Dhanyawad. Agrima Haraprasad Mahodaya va? Gayatri. Gayatri. Atra mothers also, many mothers are there. Babies also, many babies are there. No, let me ask a question, Gayatri. 1 second, please. Is this correct? Mother caresses the babies. Janani Shishun Lalayati. Is it Shishun or Shishuvaha? It is a Ukaranta. But here it is Dvitiya Karmapada. Karmapadam. Okay, you're right. Okay, thank you. Got it. Can I say now? Yeah, please. Jananyah
शिशून् लालयन्ति. लालयन्ति. सम्यक्. It's me. Students invite the teacher. Chatraha adhyapikan what do you say? Ahvayanti. Chatraha gurun ahvayanti. Adhyapikan gurun ahvayanti. So अध्यापकान् एकनिमिषम् अध्यापकान् इति वक्तव्यम्. अध्यापिका इति वदति चेत् स्त्रीलिङ्गः, तदा किं भवति? अध्यापिकाः इति बहुवचनं भवति. students is बहुवचन, छात्राः, teacher एकवचन, छात्राः गुरुम् आह्वयति. आह्वयन्ति. छात्राः आह्वयन्ति. Right. आह्वयन्ति. Right. आह्वयन्ति. अहं वदामि वा? वदतु. I will do it. Student, I should do it. वदतु. Student, छात्रः गुरुम् आह्वयति. छात्रा अत्र स्त्रीलिङ्गं. गुरु छात्रा गुरुम् आह्वयति. छात्रा बालिका आह्वयति. बालिका छात्रा. Okay. Student invites the teachers. Chhatra अथवा छात्रः गुरून् आह्वयति. गुरून् आह्वयति. छात्रा गुरून् आह्वयति. इदानीम् एतद् सर्वे सम्यक् पठितवन्तः किल? वृक्षेषु, कासारेषु, तडागेषु इति. Mahoday, I have one question. In the previous slide, not this one. Here? The one before this. So here the second last one, it's why do we say guru? The second last one and the one above that also. Isn't it, or is it just guru who? Oh, okay, guru. Gurum Chhatra gurum. Can I explain? Explain. Okay. Gurum, because we write makar, following word is swaraha. Ahoyati. Swarakshara. That's why we don't put a anuswar, but we use makar. Okay. Her question is something else, I think. Yeah. Gurum is object. Can I explain? Object. Second case. Guru, see, it's a vibhakti. Students invite the teacher. Who is invited? The teacher is invited. So gurum, chhatra here, the kata is chhatra. Gurum is karmapada. It's karmapada. Dvitiya vibhakti, no? Yes. The second case. Yeah. Guru, why? Dvitiya vibhakti. Yeah. They are inviting the teacher. Avagatam va? Mahoday. Thank you. Dhanyawad. अस्तु. अग्रे पश्यामः वा? अत्र चटकाः वृक्षः इति एकवचनं.
कः वदति इदानीं? कल्पना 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 महोदय वदतु। चटकाः वृक्षे सन्ति। चटकाः वृक्षे, अत्र बहुवचनं किल, वृक्षेषु इति वक्तव्यं। चटकाः वृक्षेषु सन्ति। शिक्षकः, अग्रिमः कः? माधवी। Okay. There is nothing wrong in saying Chatakaha Vrukshe Santi. वृक्षे सन्ति, किन्तु अत्र वयं अत्र पश्यन्तु, अत्र बहुवचनं कुर्वन्तः सन्ति, अतः तस्य वृक्ष शब्दस्य वृक्षे इति एकवचनं, वयं बहुवचनं कर्तुम् इच्छन्ति। इदानीं कमलानि कासारेषु विकसन्ति, हंसाः तडागेषु तरन्ति, बालकाः विद्यालयेषु पठन्ति। अतः अत्रापि बहुवचनस्य प्रयोगं करणीयम्। सप्तमी विभक्ति न? रामे रामयोः रामेषु। आम् आम्। माधवी। शिक्षकः गुरुकुलेषु पाठयति। सम्यक्। मीनाक्षी महोदय। But शिक्षकः, so this is for our exercise, right? Otherwise शिक्षकः is single, is ekavachanam. शिक्षकः पाठयति। कुत्र पाठयति? गुरुकुलेषु पाठयति। He teaches in many gurukulas. Supposing this is Vidyalayah, then Vidyalayeshu pathayati. Many honorary professors, they visit so many institutions. But if I have to say like ekavachanam, then Shikshakaha Gurukule pathayati. Okay. धन्यवादः। मीनाक्षी महोदय। महोदय, आपनेषु करेक्ट? आपनेषु जनाः सुवर्णं क्रीणन्ति। जनाः सुवर्णं क्रीणन्ति। कुत्र क्रीणन्ति? जनाः सुवर्णं आपणेषु क्रीडन्ति। मुरली महोदय। समुद्राः बहवः जलचराः वसन्ति। समुद्रेषु बहवः जलचराः वसन्ति। समुद्रेषु बहवः जलचराः वसन्ति। निर्मल महोदय। बहवः नद्यः पर्वतेषु उद्भवन्ति। बहवः नद्यः पर्वतेषु उद्भवन्ति। सम्यक्। निरंजन महोदय। संस्कृत भारती शिबिरं ग्रामाः चालयति। संस्कृत भारती शिबिरं ग्रामेषु चालयति। का चालयति? संस्कृत भारती चालयति। किं चालयति? शिबिरं चालयति। कुत्र चालयति? ग्रामाः इति बहुवचनम्, अतः ग्रामेषु। एकवचनमस्ति चेत् ग्रामे चालयति।
Shibrim. What is Shibrim? Shibiram Dashadina Paryantam Samskrita Bharati Samskrita Sambhashana Kaksham Chalayati. Tasya nama Shibiram iti. You can say camping also. Camp. Camp iti vaktum shakyate. Okay. भिक्षुकः मार्गः अटति भिक्षुकः मार्गेषु अटति मार्गेषु अटति प्रकोष्ठाः दीपाः सन्ति प्रकोष्ठेषु दीपाः सन्ति प्रकोष्ठेषु दीपाः सन्ति नर्तकाः नाट्यालयेषु नृत्यन्ति नाट्यालयेषु नृत्यन्ति अग्रिमः संतोष महोदय वा ओके जनाः प्रसादेषु तिष्ठन्ति जनाः प्रसादेषु तिष्ठन्ति प्रासादः इत्युक्ते किं प्रसादेषु वरांडा वरांडा वा पैलेस वरांडा प्रसादेषु तिष्ठन्ति Is it compound? कार्तिक महोदय वदति वा प्रासाद इत्युक्ते ओपन स्पेस और राजप्रासाद अथवा हॉल लार्ज हॉल एतत् टेरेस Okay, next is me, ma'am. Tundani gajaha santi. Tundani gajeshu santi. Tundani gajeshu santi. I have a question. Oh, okay, there is one more. I have a question on this page overall. I'm trying to understand. So I see apanaha, which is plural. So we said bahuvachana. So we said apaneshu. Samudraha bahuvachana. We said samudreshu. But the first chatakaha. Okay, in that case also chatakaha is bahuvachanam. So we said vriksheshu. But the second one is sikshakaha, which is ekavachanam. Gurukulaha, which is also ekavachanam. So I thought we should say sikshakaha gurukule pathayati. Yes. Initially I had that idea only while designing this. Suddenly it changed. Okay. When I was working, actually I had that idea only. I wanted to mix. Then I thought maybe it will be too confusing, so I left it. It's okay. Maybe next time I can try that. No, I think the Mahoday is stressing the bahuvachana of Saptami Vibhakti. Yes. Right. And the other question is, I've been noticing that, for example, samudraha bahavaha jalacharaha. So we said samudreshu bahavaha jalacharaha. The next sentence is bahavaha nadyaha. So can we the placing of the words? It's okay. Yeah, it's okay. Either way we can use it. That's why it is designed that way only, so that this kind of sentences also can be framed. That is the idea. Okay. Okay. Yeah, I have seen that in the homework. Bhikshukaha also singular, no? Bhikshukaha. Bhikshukaha also singular, no? Bhikshukaha. Marge, we can say. Maybe next, in the next class, I'll mix both karma vakyani, then these. Maybe I can experiment. Mahoday,
नद्यः is plural, बहुवचनम. नद्यः. Okay. नदी नद्यः. नदी नद्यो. Mahoday, then that we can also say Parvateshu Bahavaha Nadyah Udbhavati. उद्भवन्ति. आम् आम् वक्तुं शक्यते. इदानीं नाटकं कः करोति अद्य? नाटकं महोदये, गायत्री महोदये, गणेश, गायत्री, दिव्या. सिद्धाः सन्ति वा? सम्यक्. अस्तु, नाटकं पश्यामः. तदनन्तरं अस्य अभ्यासस्य कार्तिक महोदय पूर्वपीठिकाम् अहं दास्यामि वा? आम् आम् कृपया. नमः सर्वेभ्यः. इदानीम् एकं वार्तालापं शृणुमः. वार्तालापस्य सन्दर्भः पुत्री पुत्र च विद्यालयात् गृहम् आगतवन्तौ. माता गृहे अस्ति. तेषां मध्ये एकं वार्तालापं भविष्यति. अत्र पात्रपरिचयः. गायत्री महोदये मातुः पात्रम् अभिनयति. गणेश महोदयः पुत्रस्य पात्रम् अभिनयति. दिव्या महोदया पुत्र्याः पात्रम् अभिनयति. रचनां कल्पनां च दिव्या महोदया अपि गायत्री महोदय कृतवन्तौ. तस्य नाटकस्य निर्देशिका प्रीति महोदया. They mute everyone so that they can we can hear them. पुत्री पुत्र च गृहम् आगतवन्तौ. गृहस्य सन्दर्भः. अम्ब अग्रिमसप्ताहे परीक्षा भविष्यति. अम्ब मम अपि परीक्षा भविष्यति. अस्तु अस्तु, परीक्षा कदा भविष्यति? मम प्रथमपरीक्षायाः फेब्रुवरी मासे 16 दिनाङ्के आगामि मङ्गलवासरे. परीक्षायाः विषयः कः? मम प्रथमपरीक्षायाः विषयः गणितं. 10:30 माध्याह्ने 1 पर्यन्तं भविष्यति. मम प्रथमपरीक्षायाः विषयः संस्कृतं. मध्याह्ने 2:00तः 4:00 पर्यन्तं भविष्यति. अस्तु, के पाठाः सन्ति? गणितविषये अस्माकं पाठचतुष्टयम् अस्ति. संस्कृतविषये पाठत्रयम् एव अस्ति. भवतः परीक्षायाः सज्जता कथं चलति? अहं परीक्षाम् उत्तरिष्यामि. भवती चिन्तां न करोतु. अम्ब परीक्षानन्तरं हिमवत्प्रदेशं भ्रमणार्थं गच्छामः वा?
यदि परीक्षायाम् अधिकान् अङ्कान् प्राप्नुवन्ति चेत् तर्हि अहं पितरं पृच्छामि। अस्तु अस्तु, इदानीं हस्तपादं प्रक्षाल्य आगच्छतु। भोजनं सज्ज करोमि। खादति पठितुम् उपविशतु। उपविशन्तु। Thank you. धन्यवादः. Special thanks to Preeti Mahoday, Karthik Mahodaya, and Ramu Muralidharan. Yeah, they all helped on Thursday. We discussed. Thank you. Thanks a lot. सम्यक् आसीत्. अस्तु, अग्रिमकक्ष्यायां कः करोति? हर्षा, हरप्रसाद महोदय, हीना महोदय. Who is the third one? Yes. अग्रिमकक्ष्यायां भवन्तः कर्तुं शक्यते वा? But who are the three people? I didn't take the last one. हरप्रसाद महोदयः, हर्षा महोदये, हीना महोदये. Okay. सम्यक्. कुर्वन्ति वा? करिष्यन्ति वा? करिष्यन्ति. करिष्यामि. करिष्यन्ति. करिष्यामः. करिष्यामः. Three people are there. No, करिष्यामः. अस्तु. पाठे अग्रे कक्षाया प्रार्थना. प्रार्थनां कः करोति? अहं करोमि. अस्तु. इदानीं कः वदति? माधवी महोदय, भवती वदतु. I'm sorry, what am I supposed to say? Sorry. काव्यानि एतदेव. जलेषु वाहनेषु. Okay. काव्यानि पुस्तकेषु सन्ति. काव्यानि पुस्तकेषु सन्ति. मत्स्याः जलानेषु सञ्चरन्ति. जलेषु. मीनाक्षी महोदय. उद्यानेषु पुष्पाणि विकसन्ति. उद्यानेषु पुष्पाणि विकसन्ति. मुरलीधरन् महोदय. मन्दिराणि जपन्ति. मन्दिरेषु अर्चकाः जपन्ति. निर्मल महोदय. चालकाः वाहनेषु उपविशन्ति. निरञ्जन. शुनकाः गृहाणि बसन्ति. शुनकाः गृहेषु बसन्ति. What is bhasanti? Barking. रेलयानानि जनाः काशीं गच्छन्ति. रेलयानेषु जनाः काशीं गच्छन्ति. विमानानि औषधानि प्रेषयन्ति. विमानेषु औषधानि प्रेषयन्ति. मिश्रान्नं पात्राणि अस्ति. मिश्रान्नं पात्रेषु अस्ति. बालकः क्रीडाङ्गणानि
क्रीडन्ति बालकः क्रीडाङ्गनेषु क्रीडन्ति अत्र न इति तत्र टङ्कणदोषः अभवत् न न लिखितव्यम् अत्र बालकाः अपि भविष्यति क्रीडन्ति भविष्यति बालकः क्रीडाङ्गनानि क्रीडति क्रीडन्ति भविष्यति बालकाः इति लेखितव्यम् अग्रिमं सुन्दरी महोदय वा संतोष वदतु कुञ्चिकाद्वाराणि सन्ति कुञ्चिकाः द्वारेषु सन्ति कुञ्चिका संभाषण शिबिरं छात्राः संस्कृतं वदन्ति संभाषणेषु शिबिरं संभाषणेषु संभाषणशिबिरे छात्राः संस्कृतेषु वदन्ति संस्कृतं वदन् संस्कृत I didn't get this. संभाषण शिबिरेषु संभाषण शिबिरेषु छात्राः संस्कृते वदन्ति संस्कृते कृतं becomes कृते महोदय इदानीं कुत्र इति प्रश्नस्य स्त्रीलिङ्गे बहुवचने उत्पीठिकासु दोलासु सभासु नदीषु एवं भवति द्रोणीषु इति भवति इतः पूर्वं किं कृतं क्रीडाङ्गणानि पात्राणि तत्सर्वे नपुंसकलिङ्गशब्दाः ततः पूर्वं पुल्लिङ्गशब्दान् कृतवन्तः ग्रन्थः पाठः इति इदानीं स्त्रीलिङ्गशब्दं पश्यामः सुकन्या अभवत् किल सुन्दरी महोदय स्थालिकाः रोटिकाः सन्ति रोटिकाः स्थालिकेषु सन्ति स्थालिकेषु इति न स्थालिका इति स्त्रीलिङ्गशब्दः किल अतः स्थालिकासु सारी रोटिकाः स्थालिकासु सन्ति पुनः अळगप्पन् महोदय अध्यापकाः पाठशालाः पाठयन्ति अध्यापकाः पाठशालासु पाठयन्ति धन्यवादः महोदय नायकाः सभाः उपविशन्ति नायकाः सभासु उपविशन्ति नाटकाः सभासु उपविशन्ति नायकाः न नायकाः नायकाः अमी महोदय अध्यापकाः पाठशालाः अश्वशालाः तिष्ठन्ति अश्वाः अश्वशालासु अश्वाः अश्वशालासु तिष्ठन्ति आरती महोदय कपाटिकाः
धूलिः अस्ति। धूलिः अस्ति। धूलिः अस्ति। कपाटिकेषु धूलिः अस्ति। कपाटिकेषु इति न, कासु। किमर्थम्? यदि एकवचनमस्ति तदा कथं भविष्यति? कपाटिकायां। कपाटिकायाम्। अश्व? कपाटिकेषु। अश्वशालायां, सभायां, पाठशालायां, नद्यां, स्थालिकायां। अग्रिम गणेश महोदय वा? उत्पीठिकासु धूलिः अस्ति। उत्पीठिकासु धूलिः अस्ति। गायत्री महोदय। मम भक्तिः देव्यः अस्ति। मम भक्तिः देव्यासु अस्ति। देवीषु। देवीषु। किमर्थम् इत्युक्ते देवी मम भक्तिः देवीषु अस्ति। स्त्रीलिङ्गम्, अतः स्त्रीलिङ्गम् ईकारान्तः। उत्पीठिका पर्यन्तं किम् आसीत्? आकारान्तः। आकारान्तको सु आसु, ईकारान्तको ईषु ईषु इति। कूप्यः जलम् अस्ति। कूप्यः जलं कूप्ये अस्ति। जलं कूपीषु। कूपीषु। कूपेषु। किमर्थं? किमर्थं? लिङ्ग। कूपीषु। कूपीषु। कूपी। कूपी ईकारान्त। कूपी, so it is कूपीषु। ईकारान्त स्त्रीलिङ्गः, अतः कूपीषु। लेखनीः मषि अस्ति। लेखनीषु मषि अस्ति। लेखनीषु मषि अस्ति। मालासु सूत्राणि सन्ति। मालाः सूत्राणि सन्ति। कार्तिक महोदय वा? पेटिकायाम् अथवा पेटिकासु पाञ्चालिकाः सन्ति। कल्पना। निधानिकासु पुस्तकानि सन्ति। इदानीम् अत्र पश्यन्तु, श्रीरामः कुत्र वसति? वेर्। आङ्ग्लभाषायां वदामः चेत् वेर् एव। श्रीरामः कुत्र गच्छति? श्रीरामः कुत्र वसति? So for that where, how will you find the difference? In Sanskritam it is Shriramah Rajaprasade vasati. Shriramah Ayodhyayam vasati. Evameva Shriramah Ayodhyayam tishtati. Shriramah Gurum ahvayati iti. श्रीरामः कुत्र गच्छति? श्रीरामः वनं गच्छति, नन्दिग्रामं गच्छति, लङ्कां गच्छति, चित्रकूटं गच्छति इति। बालकः कुत्र अस्ति? बालकः विद्यालये अस्ति।
ग्रन्थालये पठति विद्यालये लिखति एवं बालकः कुत्र आगच्छति बालकः गृहम् आगच्छति मन्दिरम् आगच्छति गृहाणि मन्दिराणि एवं अतः आङ्ग्लभाषायां न चिन्तनीयं सदैव अस्माकं भाषायामेव चिन्तितव्यं तदेव सम्यक् अवगन्तुं तदा एव सम्यक् अवगन्तुं शक्यते अस्तु वा इदानीम् एकैकं वाक्यं वक्तुं शक्यते वा समयः अस्ति वा एकनिमिषम् 10 निमिषाणि सन्ति 10 निमेषाः भविष्यति 10 minutes प्रयत्नं कुर्वन्तु इदानीं माधवी महोदय वदतु एकनिमिषम् अत्र 6 वाक्यानि वक्तव्यं पठति पठन्ति पठिष्यति पठिष्यन्ति पठिष्यामि पठिष्यामः 6 वाक्यानि अहं पठिष्यामि अहं पाठं पठिष्यामि वयं पाठं एककार्यं करोतु प्रथमं पठति इति क्रियापदमस्ति किल पठति बालकः पठति तत्र किं कुत्र कति कदा तद् उपयुज्य वक्तुं शक्यते वा प्रयत्नं करोतु बालकः पठति बालकः किं पठति बालकः पाठं पठति ग्रन्थं पठति बालकः कुत्र पठति बालकः विद्यालयं पठति विद्यालये पठति बालकः विद्यालये पठति सम्यक् विद्यालये तत्र तद् किं पठति तदपि योजनीयं बालकः विद्यालये पुस्तकम् अथवा ग्रन्थं किं पाठं वा बालकः विद्यालये पाठं पठति कदा कति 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 बालकः विद्यालये कति मध्याह्ने पाठं पठति कति वादने कति विषये बालकः how many पुस्तकानि कति पुस्तकानि पठति तदा बालकः कति पुस्तकानि पठति बालकः विद्यालये 10 पुस्तकानि पठति 10 पुस्तकानि पठति इदानीं पठन्ति तद् अन्यः कोऽपि वदतु मुरळी महोदय वदतु अथवा मीनाक्षी महोदय छात्राः पाठं पठन्ति करेक्ट छात्राः पाठं पठन्ति छात्राः कुत्र पठन्ति महोदय प्रश्नमपि योजयतु छात्राः किं पठन्ति छात्राः पाठं पठन्ति पाठं कुत्र छात्राः पाठं कुत्र पाठं पठन्ति छात्राः विद्यालये पाठं पठन्ति कति
Kati means when. How many? How many? How many? Pancha. एवं न छात्राः कति पाठान् विद्यालये पठन्ति? छात्राः पञ्च पाठान् विद्यालये पठन्ति. कदा? Next one. कदा kada means when. Kada. छात्राः विद्यालये दशवादने पाठं पठन्ति. Correct? Okay. अस्तु. मीनाक्षी महोदय. One minute. Excuse me. Can we ask छात्राः कदा विषयः पाठान् पठन्ति? छात्राः कदा विषयः पाठं पठन्ति? न कदा इत्युक्ते when विषयः पाठः कति विषयः पाठं पठन्ति? कति विषयाः पाठे कति विषयाः पठन्ति? विषयान् पठन्ति. कति विषयान् पठन्ति? विषयान्. विषयः विषयं विषयान्. पठिष्यति. इदानीं कः? मीनाक्षी. छात्रः कुत्र गच्छति? छात्रः विद्यालये भविष्यत्कालस्य उपयोगं करणीयं. पठिष्यति. पठिष्यति, गमिष्यति, वाट् एवर्. ओके. छात्राः कदा विद्यालये गमिष्यति? That question should be asked in the same pattern. You have to follow. किं कुत्र कति कदा इति पठितवन्तः किल? तदेव क्रमेण गच्छतु. ओके. कदा? इदानीम् अत्र किम् इति गमिष्यति तस्य विषये किं गच्छति न. अतः विद्यालये कदा गमिष्यति? कुत्र गमिष्यति? You cannot apply this kim question to गमिष्यति. अतः कुत्र, किं कुत्र. Second question is कुत्र. कुत्र गमिष्यति? छात्रः कुत्र गमिष्यति? छात्रः कुत्र गमिष्यति? छात्रः विद्यालये गमिष्यति. विद्यालयं गमिष्यति. गोस्. विद्यालयं गमिष्यति. कदा? छात्राः कदा? कुत्र नास्ति. छात्रः विद्यालयं कदा गमिष्यति? छात्रः श्वः गमिष्यति. श्वः गमिष्यति. छात्रः श्वः विद्यालयं गमिष्यति. अत्र कति इत्यपि न समीचीनम्. अतः तस्य अत्र उपयोगं नास्ति. अस्तु, समापयामः. किञ्चिदपि प्रश्नाः सन्ति चेत् तत्र गणे स्थापयन्तु. तत्र चर्चां कुर्मः. अस्तु वा? Can we ask the question later or when? Can you ask in the chat session? We have the group, no, in Signal. I don't use Signal, man. Oh, okay. Astu पृच्छतु महोदय. Okay, this is regarding
cha. Api and cha. Api and cha. Okay, I will say Ramaha asti, Bhimaha asti, Somaha asti. Then can I say Ramaha, Somaha, Bhimaha, cha, santi? Santi. Is that correct? Yes. Okay. Let's take this sentence. The teacher, I mean the person who corrected this. Saha mama karyam karoti. Saha tava karyam karoti. So use the cha here. I wrote saha mama kama tava cha karyam karoti. Is that correct? Yes, it is correct. Oh, they corrected it. Okay. Okay, so when do you, okay, now Rama, Bhima and Soma are three different people. That is why we say Santi. Okay. Then Ramaha Lanke asti. Lankayam asti. Lankayam asti. Ramaha Vane asti. Ramaha Ayodhyayam asti. Okay, in this case, can I say Ramaha Ayodhyayam Vane Lankayam San asti. Cha asti. Cha asti. Okay. It is a little bit confusing between when to use asti and when to use santi in such cases. It comes with practice. Don't worry. By the end of this course, you will be experts. You will be teaching me. Yes. Okay. I'll be learning from you. I don't think so, but it's all right. Definitely. That day will come. Astu. Samapayamah va? Om sarve bhavantu sukhinah. Sarve santu niramayah. Sarve bhadrani pashyantu. Ma kaschid dukkha bhag bhavet. Om shanti shanti shanti. Hari Om. धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय।